बाधाकरीं भवाब्धेः आधाराद्यम्बुजेषु विचरन्तीम् आधारीकृतकाञ्चीं बोधामृतवीचिमेव विमृशामः। कलयाम्यन्तः शशिधरां कलयाङ्कितमौलिममलचिद्वलयाम् अलयामागमपीठी निलयां वलयाङ्कसुन्दरीम् अम्बाम्। शर्वादिपरमसाधका गुर्वाणीताय कामपीठजुषे सर्वाकृतये शोणिमा गर्वाय समर्प्यते हृदयम्। समया सान्ध्यमयूखैः समया बुद्ध्या सदैव शीलितया उमया काञ्चीरतया न मया लभ्येत किन्तु तादात्म्यम्। जन्तोस्तव पदपूजना सन्तोषतरङ्गितस्य कामाक्षी बन्धो यदि भवति पुनः सिन्धूरम्भस्सु बम्भ्रमीति शिला। कुण्डलिकुमारि कुटिले चण्डिचराचरसवित्रि चामुण्डे गुणिनि गुहारिणि गुह्ये गुरुमूर्ते त्वां नमामि कामाक्षी। अभिधाकृतिर्भिदाकृतिः अचिदाकृतिरपि चिदाकृतिर्मातः अनहन्ता त्वमहन्ता भ्रमयसि कामाक्षि शाश्वती विश्वम्। शिव शिव पश्यन्ति समं श्रीकामाक्षी कटाक्षिताः पुरुषाः विपिनं भवनममित्रं मित्रं लोष्टं च युवतिबिम्बोष्टम्। कामपरिपन्थि कामिनि कामेश्वरि कामपीठमध्यगते कामदुघा भवकमले कामकले कामकोटिकामाक्षी। मध्ये हृदयं मध्ये निटलं मध्ये शिरोऽपि वास्तव्यां चण्डकरशक्रकार्मुका चन्द्रसमाभां नमामि कामाक्षीम्।